वाणी वाणी वाणी। पौराणिकी पौराणिकी पौराणिकी। यं यं यं। प्रथयति प्रथयति प्रथयति। महितं महितं महितं। प्रेक्षणं प्रेक्षणं प्रेक्षणं। कैटभारेः कैटभारेः कैटभारेः। शक्तिः शक्तिः शक्तिः। यस्य यस्य यस्य। इषु इषु इषु। दंष्ट्रा दंष्ट्रा दंष्ट्रा। नख नख नख। परशु परशु परशु। मुख मुख मुख। व्यापिनी व्यापिनी व्यापिनी। तत् तत् तत्। विभूत्यां विभूत्यां विभूत्यां। कर्तुं कर्तुं कर्तुं। यत् यत् यत्। तत्त्वबोधः तत्त्वबोधः तत्त्वबोधः। न न निशितमतिभिः निशितमतिभिः निशितमतिभिः। नारद नारद नारद। आद्यैः आद्यैः आद्यैः। च च शक्यः शक्यः शक्यः। दैवीं दैवीं दैवीं। वः वः वः। मानुषीं च मानुषीं च मानुषीं च। क्षिपतु क्षिपतु क्षिपतु। सः सः सः। विपदं विपदं विपदं। दुस्तरां दुस्तरां दुस्तरां। अस्त्रराजः अस्त्रराजः अस्त्रराजः। वाणी पौराणिकीयं वाणी पौराणिकीयं वाणी पौराणिकीयं। प्रथयति प्रथयति प्रथयति। महितं महितं महितं। प्रेक्षणं कैटभारेः प्रेक्षणं कैटभारेः प्रेक्षणं कैटभारेः। शक्तिर्यस्य शक्तिर्यस्य शक्तिर्यस्य। इषु इषु इषु। शक्तिर्यस्येषु शक्तिर्यस्येषु शक्तिर्यस्येषु। दंष्ट्रा दंष्ट्रा दंष्ट्रा। शक्तिर्यस्येषु दंष्ट्रा शक्तिर्यस्येषु दंष्ट्रा शक्तिर्यस्येषु दंष्ट्रा। नखपरशुमुख नखपरशुमुख नखपरशुमुख। व्यापिनी व्यापिनी व्यापिनी। तद्विभूत्यां तद्विभूत्यां तद्विभूत्यां। कर्तुं कर्तुं कर्तुं। यत्तत्त्वबोधो यत्तत्त्वबोधो यत्तत्त्वबोधो। न निशितमतिभिः न निशितमतिभिः न निशितमतिभिः। नारदाद्यैश्च नारदाद्यैश्च नारदाद्यैश्च। न निशितमतिभिर्नारदाद्यैश्च न निशितमतिभिर्नारदाद्यैश्च न निशितमतिभिर्नारदाद्यैश्च। शक्यः शक्यः शक्यः। दैवीं वो दैवीं वो दैवीं वो। मानुषीं च मानुषीं च। मानुषीं च क्षिपतु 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 सविपदं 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 दुस्तरामस्त्रराजः दुस्तरामस्त्रराजः दुस्तरामस्त्रराजः। वाणी पौराणिकीयं प्रथयति महितं प्रेक्षणं कैटभारेः। वाणी पौराणिकीयं प्रथयति महितं प्रेक्षणं कैटभारेः। वाणी पौराणिकीयं प्रथयति महितं प्रेक्षणं कैटभारेः। शक्तिर्यस्येषु दंष्ट्रा नखपरशुमुखव्यापिनी तद्विभूत्याम्। शक्तिर्यस्येषु दंष्ट्रा नखपरशुमुखव्यापिनी तद्विभूत्याम्। शक्तिर्यस्येषु दंष्ट्रा नखपरशुमुखव्यापिनी तद्विभूत्याम्। कर्तुं यत्तत्त्वबोधो न निशितमतिभिर्नारदाद्यैश्च शक्यः। कर्तुं यत्तत्त्वबोधो न निशितमतिभिर्नारदाद्यैश्च शक्यः। कर्तुं यत्तत्त्वबोधो न निशितमतिभिर्नारदाद्यैश्च शक्यः। दैवीं वो मानुषीं च क्षिपतु सविपदं दुस्तरामस्त्रराजः। दैवीं वो मानुषीं च क्षिपतु सविपदं दुस्तरामस्त्रराजः। दैवीं वो मानुषीं च क्षिपतु सविपदं दुस्तरामस्त्रराजः। वाणी पौराणिकीयं प्रथयति महितं प्रेक्षणं कैटभारेः। शक्तिर्यस्येषु दंष्ट्रा नखपरशुमुखव्यापिनी तद्विभूत्याम्। कर्तुं यत्तत्त्वबोधो न निशितमतिभिर्नारदाद्यैश्च शक्यः। दैवीं वो मानुषीं च क्षिपतु सविपदं दुस्तरामस्त्रराजः।